साईनाथ महाराज की ओम आंध्रपूर नीरांध्र शुद्धात्म महामृतमारा इंग्लसे दुष्टाते नाध्याय ओम गससुगे विष्णुकंडेर दृश्मास्त्रः मूले सर्वमध्ये मातृदुक्षो देवंद्र ऋग्वेद द्रवेदो सामलिंगैस्तनाकलसे सुधावते पवित्रे परिशिष्टरुद्रापवाद्रविस्वापुजन्याव प्राणाव आपपसवापर्वमुर्पापसंबाणप विराडापरमदा गुष्याप ज्योति गुष्याप जोगुष्यापमपत्रवदेवरापप्रभस्वराप गेतमने सेवा गोदावरी चंद्रवराजंदकावेन्द्रमर्पस्वाहात्रवरेण्यप्रकोदंद्रमदोदयातु अपवित्राप्तवाद्रवस्तांगरपवाजिस्वयवन्नरेगाक्षं सवाभ्यान्तरेकाक्षं महापुष्पं गृहीत्वा ध्यानं कुर्यातु अपवित्रपुत्रवाद्रवस्तांगरपवाजिस्वयवन्नरेगाक्षं सवाभ्यान्तरदेवं गणानान्त्वा गणपतिगम्भवाभें वीरान् उपवस्त्रवस्त्रवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्वरान् श्रवन्नोदिविश्वसादरवं साजेश्वराभ्ये आत्मा रामायुर्भे तन्नो दत्तसायि प्रचोदयात् तत्सादरभावं ध्यायामि दर्पमि आवाहयामि आवाहनसप्यन्नवर्णसंमात्राः दुम्पुष्पडम्बादारविन्द्य पाद्यसप्यमे अस्ते गंसप्यमे मुखरात्मसासन्धोस्नानमापोहिस्तावा ये भोस्तान् भुजिरात्रां हेरण इजरन्तस्वाजितेन हावसुतेरमाद्रः स्वरङ्गं वा चक्षायरवरः आपोदिनीराधनः वम् आपोहिस्तामि भोस्तान् भुजिरात्रां हेरण इजक्षेयवसवन्तस्वाजितेन उसुतेरवमाद्रः स्वरङ्गं वा चक्षायरवरः आपोदिन्दरभावं शुद्धोदक्षिणम् आपोहिस्ताम ये भोस्तान् भुजिरात्रां हेरण इजरन्तस्वाजितेन उसुतेरवमाद्रः स्वरङ्गं वा चक्षाय यतनपद आपोदिनीयधातनः वम् शुद्धोदक्षिणासुप्यावेवम् आपोहिस्ताम गोस्तारुद्रस्वाजितेन हावसुतेरमाद्रः स्वरङ्गं वा चक्षायरवरः शुद्धोदक्षिणाभिः स्नानान्तर्जितं शुद्धा आचमनीयं स्वप्यामि शुद्धोदकस्नान्तरवरावं क्षेत्रज्ञान्तकरिष्येवम् आप्याजस्वसमेतरे वस्वसंवासङ्ग्रेसन्नोर्दृशंवरणा सर्वप्रभा तन्नो इन्द्रवृत्परिः तन्नो विष्णुरुक्रमस्तेवायुधं वा प्रतिष्ठिमादिमेव प्रत्यक्षं ब्रह्मावदिष्यामि वं शान्ति शान्ति शान्तिः ओम सहस्रशीर्षा प्रशान्तस्मिञ्जोदारुणिभेवङ्कारविज्ञायाकारमुख्यविन्देवे स्वस्तिरस्रा वक्तर्मानसेभ्यः वोद्धं जगारपन्सन्नोदरपदे सञ्जलिस्परे वं शान्ति शान्ति शान्तिः ओम सहस्रशीर्षा पुरुषा सहस्राक्षसहस्रपाद सभविन् विस्मरावत्ता अच्युतधाङ्गलं पुरुष एवेदकं सर्वं यद्भूतं विश्वव्यं उदामृतत्पश्येषानः यदन्नेनाद्रोहते एतावानिष्टमहिमा अरोध्याय गुष्टपुरुषः आरोच्च विश्वाभूतानि विवादस्यामृतं धिवे विवादोर्द्वित्पुरुषः आरोच्चहाववात्मनः तदा विश्वं चक्रावतः शासनानसनयभिः तस्मात् विराडदायिरा व्याजोदिपुरुषः तदा चोवस्तरिस्तर पश्चाद्भूमिमरोवनः यत्पुरुषैरभिषात् देवायज्ञवतन्मदा वसन्तोत्ससीराज्ञं ग्रेस्मयद्विस्तृतभिः सप्तास्यासंवृदयः ये सप्तसविप्रदाः देवायज्ञन्धन्वानाम् अबद्धं पुरुषं पशुं तं यज्ञं परे परोक्षं पुरुषं जातमकृतः तेन देवायन्ता साध्यार्षयस्ते तस्मात् जिज्ञासृतः ऋतस्यामार्गरे चन्धाकं श्रीग्रे तस्मात् तस्माध्याता आझावयः तत्पुरुषं वदतः कतिधाभ्यकल्पयन् मुखं कवत्सगाबाहु कावूरुपादाश्चरे ब्रह्मणस्य मुखमासीत् बाहुराजिन्नकृतः गोरोदरद्वैश्यः पद्भ्यागं शूद्रोपदायतः चन्द्रमा मनसो जातः चक्षुसूर्योपदायत मुखादिन्द्रश्चाग्निश्च प्रणाद्भाजिरदायत नाभ्यं मासेन्दरिक्षं शेषाभ्यौ समुद्र पद्भ्यां भूमिधस्रोत्रात् तदा लोकागमकल्पयन् वेदाहमेतं वृषं महान्तम् आदित्यवन्नं तपदस्तवारे सर्वाणि देवानि विदिष्टतीरः नामानुकुत्वावलिञ्जरास्ते धातावरस्राज्यमराजहारां चक्रप्रविद्वां प्रतिशस्त्रस्रः तभेवं विद्वानमृतः भवति नान्यः पन्था अजनाजवद्रे यज्ञे किं तदेवास्तानि तन्मानि पदमान्यासन् ते हनाकमसन्ते यत्र पूर्वे साध्यात् सन्तदेवाः अभ्यः सम्भूतपृथिव्येरसाश्च विश्वकर्मणस्तमबद्धरादि तस्यादिष्टविरोधो भवेति तत्पुरुषस्य विश्वमादानवज्ञे वेदाहमेतं पुरुषं महान्तम् आदित्यवन्नं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विजिरेजनाय प्राज्ञापतिसर्गेणः आधायमानो बहुधा विजायते तत्शरीरां परिजानन्ति मरीचीनां वधवस्यन्त वेदः यो देवेभ्यो आत्मरिः यो देवानां रोधः पूर्वो यो देवेभ्यो जातः नमो रसाय ब्राह्मयर्जं ब्राह्मं जनिन्दः देवा अग्रेऽस्मिन्
यस्वैवं ब्राह्मणो विद्यादोदस्रे वाचन्वसेरे स्तरे लक्ष्मी रात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनं व्याप्तमिष्टं मणिशाना अमं मणिशाना शरवं मणिशाना तस्मिञ्जोरारिभेवं कारपज्ञाय घातं विद्यपदे दैवे स्वस्तिरस्सनास्तरमानसेभ्यः बोद्धं दिगारं सन्नो द्रपदे सञ्चरस्परेव शान्तिः यस्ते मन्यावरद्भद्रसायकासः बोधः पुष्करे विश्वमानतो साक्ष्यामरासवार्यन्वया आजदान्दहस्पतेन सहसा सहस्पराः मञ्जरेन्द्र मञ्जरे वासुरेव मञ्जरहोरावरणाचारवेद मन्यं विषयते वारदेव्यां वाहिना मञ्जोरपदा सरोषाः अभिः मञ्जोरपदस्तवे यातपदायां विधिस्त्रोन अमित्रः पुत्रः रस्सः विश्वावसो जावरात्मन्नः संभिवन्याविवात्योजासयं भोर्भामा भीमातिशाः विश्वादर्शने सहरे सह वानस्वास्वादप्रधनासुरेः भागस्सन्नमपरेतु स्फिरवक्रत्वादवदस्तप्रेरः वन्त्वा मन्नकृतुजहेलाहं स्वादनोर्बलदेयायवेः भजन्ते स्तुभमे हर्वान्विशेषेण सहरे विश्वराजः मन्या वज्रन्दविमावृत्सहना वदस्यान्धवाध्यापे अभिप्रेषि दक्षिणतो भवामेधा पुत्राणि जङ्गनामभूरि जुहोमिरेतरणं मध्वक्रामोपां सप्रथमापि भाव त्वया मन्योतरतमार्दन्दोर्तमानाशो त्रिसदावृत्वः विघ्नेषु वायुधा सन्धिसाना अभिप्रियन्दनरोऽग्निरूपाः अग्निरवमन्योरिशिरासः स्वसेरान्नस्वहरे होतेति अत्वा यत्रोन्भवजस्तवेरबोधो विमानो मृतोर्जस्व सहस्वमन्योभिमादिवस्पेरुचन्द्रन्बाहि तत्रो न उग्रन्देवादनन्वारदेवसेवसन् नयसयकजत्वम् एको भवनावसं तवसं समर्ये सन्तरादे अकर्तकत्वया यदा वयन्तमन्तं गोसमजयाजगन्वहे विजयेशाकृन्द्र एवानमब्रव अस्माकं मन्यमरभावेह प्रियन्ते नाम श्रुत्मारवस्यदा भूत आभूत्यासहदावद्रसायकथा विभग्यवबोधपुत्रं कृत्वा न मन्यो सह मेध्ये महाधनस्तपरहो न संदृते संसस्तन्धनभव्यं समाकृतवस्पभ्यो दत्ताम्रणस्तमन्यः यन्दनानादेशत्रवपराजनां स आवरणीयं धर्मरागान् धर्मराजिञ्जेव धर्मरातेन्द्रस्तत्रार्वगातं धर्मरा सर्वा आवृषोदेमा सन्दावृतवेश्वन्दरक्षिन्दो न देभ्य जवयन्नस्तो जवादिश प्रतिशबद्दिश नाप विश्वरपरिवान्त सर्वदस्या दिश्यान्तिः ॐ हिरण्यवर्णां हिरण्यं सुवर्णरजस्रां चन्द्रां हिरण्यं लक्ष्मीं जातवेद मा भारां मा भः जातवेद त्वेमर्वगावने स्यान्नविन्धेयं गावस्वं प्रसादम् अश्वपूर्वाणमध्यामस्त्रात् प्रबोधिनीं श्रीं देवीप्ये श्रीर्मा देवीशाङ्गं स्वस्फुरान्नप्राकारामाद्रा ज्वलन्दें दत्तां तृप्यन्दें पद्भे स्थिरा पद्मनां तापन्द्रां प्रभासाद्रा ज्वलन्दें श्रीं लोके सावतं तां पद्भिने विसृतलक्ष्मीन्मेनस्य रात्परं मादित्यवन्ने प्रवनसोति जातो वनस्पतिस्तुक्षोपगिलहात् सबलान् सर्वयान्तमायान्तरायास्तवाक्या अलक्ष्मीः वैतुमाहान् देवसा कीर्तिस्मनिरासः प्रातर्भूसोऽस्मिराश्चेऽस्मिन् कीर्तिबुद्धिन्द्रात्मेक्षुपिवातमनान् ज्येष्ठां लक्ष्मीन्नास्याभम्बवतोपसुद्धिन्सा सर्वान्नदमे गृहादकण्ठद्वारान् दुरादरसानित्यवस्तां करेशिनेः मे स्फुरेकं सर्वभूतानां तां श्रीर्मे वदर अलक्ष्मीर्मेन सरोमनसक्काममाकोजिं वाचः सत्यपथे पथे पथो नागं पुरोपमन्यस्य मयश्रे श्रेयामसा कर्तुमेन प्रजाभूता मया सम्भवगद्वान् श्रीं मासमे कुले मातरं पद्मवाणीं मापसन्दिग्धान् क्लेशमसे गृहे च देवीं मातरकं श्रीं मासमे गृहे आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेमालिं सूर्यां हृण्मयीं लक्ष्मीं जातवेदमावः आर्द्रां पुष्करिणीं मस्यं सुवर्णां हेमालिं सूर्यां हृण्मयीं लक्ष्मीं जातवेदमावः तां महावाचारवेद लक्ष्मीं ब्राह्मणे स्यान्नभवं भावो विश्वस्वाहादिन्देयं गुरुधानं श्रीप्रेरभूत्वा योयाराज्यमन्नः श्रीप्रजस्त्राश्रीयां नम्भेदानगस्तेवाट्ले देवस्त्रार्जेस्ते त्रिपुत्रा श्रीं श्रीदेवदेवरामधारणे भगवोरुमाख्यपतिं भवेत् महाआत्माख्ये सत्यं भवास्त्राय भूताय धनदाय महाधर्मं भैवे सर्वकामान्ततिष्ठये पुत्रसौतं कार्यमस्तस्व सोनां पौर्णमादाय सन्तं क्रोर्मान्ना भावलक्ष्मीभीषाणां प्रिया भाम्रिवेश्वरचन्द्रसूर्याग्निर्भावां ते महालक्ष्मी भवास्महे द्रवग्नर्भिन्मायोदनं शौर्य धनमधो धनमन्द्रो बृहस्पतिं प्रणं नमस्करे वैन जय सोमन्दरसौन्दरः सोमन्दरस्वरानिरोपरि अक्षोदरवाक्षलन्न भूनासवादज्ञानामस्तानां विश्वसन्निवेशरावसम्पदेवभावरि सोहन्दरवबीजानमस्मादिहोदिः
ये पुष्पेन पद्महस्ते वत्सालये पद्मनायराज्ये विष्णुप्रिये वत्समनोरमोदे मध्ये बोला श्री साईनाथ महाराज की, बोला श्री साईनाथ महाराज की। ओम मंदकर्पूर नीलांध्र